ॐ श्रीमहागणाधिपतये नमः। श्रीमहासरस्वत्यै नमः। श्रीगुरुभ्यो नमः। हरिः ॐ। अथ श्रीकालभैरवकवचम्। ॐ अस्य श्रीभैरवकवचस्य आनन्दभैरवर्षिः अनुष्टुप्छन्दः श्रीवटुकभैरवो देवता बं बीजं हरीं शक्तिः प्रणवकीलकं मम अभीष्टसिद्ध्यर्थे जपे विनियोगः। ॐ सहस्रारे महाचक्रे कर्पूरधवले गुरुः पातु मां वटुको देवो भैरवः सर्वकर्मसु। पूर्वस्यामसिताङ्गो मां दिशि रक्षतु सर्वदा। आग्नेयाञ्च रुरुः पातु दक्षिणे चण्डभैरवः। नैऋत्यां क्रोधनः पातु उन्मत्ताः पातु पश्चिमे। वायव्यां मां कपाली च नित्यं पायातु सुरेश्वरः। भीषणो भैरवः पातु उत्तरस्यां तु सर्वदा। संहारभैरवः पातु पायादीशान्यां च महेश्वराः। ऊर्ध्वं पातु विधाता च पाताले नन्दको विभुः। सिद्ध्यो जातस्तु मां पायातु सर्वतो देवसेवितः। रामदेवो वनान्ते च वने घोरस्तथावतु। जले तत्पुरुषः पातु स्थले ईशान एव च। डाकिनी पुत्रकः पातु पुत्रान् मे सर्वतः प्रभुः। हाकिनी पुत्रकः पातु धारास्थूलाकिनी सुतः। पातु शाकिनिका पुत्रः सैन्यं वै कालभैरवः। मालिनी पुत्रकः पातु पशूनश्वान् गजांस्तथा। महाकालो वतु क्षेत्रं श्रियं मे सर्वतो गिरा। वाद्यं वाद्यः प्रियः पातु भैरवो नित्यसम्पदा। इति श्रीकालभैरवकवचं सम्पूर्णं। सर्वे जनाः सुखिनो भवन्तु, लोकाः समस्ताः सुखिनो भवन्तु। ॐ नमः शिवाय।